इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। केन्द्रीय मन्त्रिमण्डलेन 12 नूतनाः ग्रीनफील्ड औद्योगिक स्मार्ट सिटी इत्येतानि नगराणि अनुमोदितानि। प्रधानमन्त्री जनधन योजनायाः च अद्य 10 वर्षाणि पूरितानि। अस्याः योजनायाः अन्तर्गतं 53 कोटितः अधिकांशतः लाभार्थिनः लाभान्विताः जाताः। अद्य जम्मूकश्मीरे विधानसभा निर्वाचनस्य प्रथमचरणाय नामांकनपत्रस्य निरीक्षणं प्रचलति। अपि च भारतीय पैराओलम्पिक क्रीडकानां 84 सदस्यानां दलम् अद्य पेरिस नगरे आयोक्ष्यमाणासु क्रीडासु पदकानि विजितुं तत्परं सज्जं च अस्ति। अथ वार्ताः विस्तरेण। देशस्य प्रौद्योगिक परिदृश्यस्य परिवर्तनाय राष्ट्रिय औद्योगिक वीथि विकास कार्यक्रमस्य अन्तर्गतं 12 नूतनानि ग्रीनफील्ड औद्योगिक स्मार्ट सिटी इत्येतानि नगराणि अनुमोदितानि। नवदिल्ल्यां मन्त्रिमण्डल सभायाः अनन्तरं वार्ताहरान् सम्बोधयन् सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् एतेषु औद्योगिक क्षेत्रेषु संयुक्तरूपेण अनुमानित निवेशः 2,628 कोटिरूप्यकाणि भविष्यति। सर्वकारीय प्रमुख वित्तीय समावेश योजनायाः प्रधानमन्त्री जनधन योजनायाः च अद्य 10 वर्षाणि पूरितानि। अस्याः योजनायाः अन्तर्गतं 53 कोटितः अधिकांशतः लाभार्थिनः लाभान्विताः जाताः। प्रधानमन्त्री नरेन्द्र मोदी सर्वेभ्यः लाभार्थिभ्यः अभिनन्दनं कृतवान् ये योजनैषा सफलं कृतवन्तः। तेभ्यः धन्यवादं च दत्तवान्। सामाजिक सञ्जाल माध्यमेन प्रधानमन्त्रिणा उक्तं यत् आर्थिक समावेशं वर्धयितुं कोटिशः जनानां विशेषतः महिलाभ्यः युवभ्यः वञ्चितवर्गस्य सदस्येभ्यः च सम्मानं प्रदानाय जनधन योजना सर्वोपरि अभवत्। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः प्रोक्तवती यत् एषा योजना निर्धनवर्गान् आर्थिक मुख्यधारायां समावेशनं करोति, वञ्चितवर्गस्य विकासे च महत्वपूर्णां भूमिकां निर्वहति। अद्य जम्मूकश्मीरे विधानसभा निर्वाचनस्य प्रथमचरणाय नामांकनपत्रस्य निरीक्षणं प्रचलति। जम्मूकश्मीरस्य विधानसभा निर्वाचनस्य प्रथमचरणाय नामांकनं ह्यः सम्पन्नम्। अस्मिन् चरणे 6 जनपदानां 24 आसनेषु सितम्बरमासस्य 18 दिनाङ्के मतदानं भविष्यति। प्रदेशे मतदानं सितम्बरमासस्य अवशिष्टयोः चरणद्वयोः कृते 25 दिनाङ्के एवं अक्टूबरमासस्य प्रथमे दिनाङ्के भविष्यति। निर्वाचनस्य परिणामाः अक्टूबरमासस्य 4 दिनाङ्के उद्घोषिताः भविष्यन्ति। सर्वोच्चन्यायालयेन संगठितस्य राष्ट्रिय कार्यदलस्य NTF इत्यस्य अद्य राज्यस्य मुख्यसचिवैः आरक्षि महानिदेशकैः च सह चिकित्सकानां सुरक्षायाः अल्पकालिकोपायानां विषये चर्चा कृता। सभायाः सहाध्यक्षता केन्द्रीय गृहसचिवेन स्वास्थ्यसचिवेन च आभासीय माध्यमेन कृता। चिकित्सकानां सुरक्षा संरक्षा कार्यस्थितीनाम् अनुशंसा कर्तुं सर्वोच्च न्यायालयेन कार्यदलस्य स्थापना कृता अस्ति। ह्यः केन्द्रीय मन्त्रिमण्डल सचिवः नवदिल्ल्यां कार्यदलस्य प्रथमोपवेशनस्य अध्यक्षतां कृतवान् आसीत्। सभायां विविध विषयेषु सविस्तरं चर्चा प्रतिपादिता। कार्यदलस्य सदस्यैः स्वीय प्रस्तावः अपि संस्थापिता। भारत ऋतु विभागेन गुजरातस्य अनेकेषु जनपदेषु आगामिषु 48 होरासु रक्तवार्णिकी सञ्चेतना प्रसारिता अस्ति। सौराष्ट्रे कक्षे च विभिन्नस्थानेषु अत्यन्तं प्रचण्डवृष्टिः भविष्यति। वडोदरा अहमदाबादं च समेत्य गुजरातस्य विभिन्न जनपदेषु अपि ऋतुविभागेन आकस्मिक जलाप्लवस्य समाह्वानस्य सञ्चेतना प्रसारिता अस्ति। राज्यस्य 200 अधिकं स्थानेषु विगतासु 24 होरासु लघुतः अतिवृष्टिः अभवत्।
प्रधानमन्त्रिणा नरेन्द्र मोदिना गुजरातस्य मुख्यमन्त्रिणा भूपेन्द्र पटेलेन सह दूरभाषमाध्यमेन वार्तालापं कृत्वा जलाप्लवस्य समाह्वानं निवारणाय केन्द्रात् सर्वविध सम्भव सहायतायाः आश्वासनं दत्तम्। अस्माकं संवाददाता उक्तवान् यत् मुख्यतया वडोदरा नगरे जलाप्लवग्रस्त मण्डले साहाय्योद्धार कार्यक्रमाः प्रचलन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उत्तरप्रदेशे उत्तर रेलवे विभागेन 8 रेल स्थानकानां नामानि परिवर्तितानि। सम्बन्धिताधिकारिभ्यः नाम परिवर्तनस्य अनुमोदनं प्राप्त्यानन्तरं तत्कालप्रभावेण लखनऊ विभागस्य स्थानकेषु भविष्यति। नूतनानि नामानि सन्ति कासिमपुर हाल्ट अधुना जॉयस सिटी इति अस्ति। जयस इत्यस्य नाम परिवर्त्य गुरु गोरखनाथ धाम इति, मिसरौली इत्यस्य नाम परिवर्तनानन्तरं मां कालिकन धाम इति, बानी इत्यस्य नाम स्वामी परमहंस इति, निहालगढ़स्य नामकरणं महाराजा बिजली पासी, अकबरगंज इत्यस्य नूतनं परिचयः अस्ति मां अहोरवा भवानी धाम, वारिसगंज हाल्ट इत्यस्य नामकरणं अमर शहीद भाले सुल्तान इति, फुर्सतगंज अधुना तपेश्वरनाथ धाम अस्ति। विदेश मन्त्रालयेन उक्तं यत् कतरस्य अधिकारिभिः गुरुग्रन्थ साहबस्य 2 सारूपौ दोहा नगरे भारतीय दूतावासाय समर्पितौ। अनुमोदनं विना धार्मिक प्रतिष्ठानस्य सञ्चालन सम्बन्धे प्रकरणे भारतात् सरूपाः गृहीताः आसन्। मन्त्रालयेन विज्ञप्तौ कतर सर्वकारस्य गुरुग्रन्थ साहबस्य स्वरूप समर्पणे धन्यवादः प्रदत्तः। मन्त्रालयेन कतरदेशे अन्येषु वा देशेषु सर्वे भारतीय नागरिकाः अपि समाहूताः यत्ते सर्वेषु विषयेषु स्थानीय विधीनां नियमानां च अवधानेन पालनं कुर्युः। मालवान नगरे छत्रपति शिवाजी महाराज्ञः प्रतिमायाः पतनस्य विरोधे महाविकास अघाड़ी इत्यनेन दलेन हुतात्मा वीर भट स्मारकतः मुम्बई नगरस्य गेटवे ऑफ इंडिया इति पर्यन्तं सितम्बरमासस्य प्रथमे दिनांके प्रातः 11 वादने पदयात्रायाः घोषणा कृता अस्ति। मुम्बई नगरे वार्ताहर सम्मेलने शिवसेना नेता उद्धव ठाकरे इत्येषः उक्तवान् यत् वायोः प्रतिमा पातिता इति वक्तव्यम् अस्वीकार्यम्। श्री ठाकरे उक्तवान् यत् 24,200 लोकसभा निर्वाचनं दृष्ट्वा गतवर्षे शीघ्रतायाम् एषा प्रतिमा स्थापिता। शरद पवारः सर्वकारस्य आलोचनां कृतवान् यत् एषा घटना तस्य निरीक्षणे भ्रष्टाचारं प्रतिबिम्बयति इति। कांग्रेस नेत्रा नाना पटोले इत्यनेन अपि उक्तं यत् द्वितीय दिनात् सितम्बरमासस्य आरभ्य सर्वेषु ग्रामेषु विरोधः नैरन्तर्येण भविष्यति। भारतीय पैराओलम्पिक क्रीडकानां 84 सदस्यानां दलम् अद्य पेरिस नगरे आयोक्ष्यमाणासु क्रीडासु पदकानि विजितुं तत्परं सज्जं च अस्ति। अद्य पर्यन्तं पैरालम्पिक क्रीडायां प्रेषितम् इदं भारतस्य बृहत्तमं दलमस्ति। 21,200 तमे वर्षे टोक्यो पैराओलम्पिक क्रीडायां भारतं 5 स्वर्णपदकानि समेत्य 19 पदकानि प्राप्य समग्र क्षेत्रेषु 24तमं स्थानम् अवाप्नोत्। अन्ते मुख्यवार्ताः पुनरेकवारम्। केन्द्रीय मन्त्रिमण्डलेन 12 नूतनानि ग्रीनफील्ड औद्योगिक स्मार्ट सिटी इत्येतानि नगराणि अनुमोदितानि। प्रधानमन्त्री जनधन योजनायाः अद्य 10 वर्षाणि पूरितानि। अस्याः योजनायाः अन्तर्गतं 53 कोटितः अधिकांशतः लाभार्थिनः लाभान्विताः जाताः। अद्य जम्मूकश्मीरे विधानसभा निर्वाचनस्य प्रथमचरणाय नामाङ्कनपत्रस्य निरीक्षणं प्रचलति इति वार्ताः।